शङ्करा शम्भो शम्भो शङ्करा। ॐ शिवोऽहं ॐ शिवोऽहं रुद्रनामं भजेऽहम्। हर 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 महादेव। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीहसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमः योभवे च नमः शङ्कराय च यष्कराय च नमः शिवाय।